दैवैः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तद्विपदेः सिञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। शुद्धस्फटिकशङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदा शिवमहं भजे। ॐ चिञ्च मे मयिञ्च मे प्रियञ्च मनकामश्च मे कामश्च मे सौमनश्च मे भद्रञ्च मे श्रेयश्च मे वसश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षितिश्च मे संविश्च मे गात्रञ्च मे सोश्च मे प्रसोच मे सीरञ्च मे लयश्च मे ऋतञ्च मे अमृतञ्च मे लक्ष्मञ्च मे अनामायाश्च मे जीवातश्च मे देवायत्रञ्च मे अनमित्रञ्च मे अभञ्च मे शुकञ्च मे शयनञ्च मे शुषा च मे सुधीनञ्च मे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं दत्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हत्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि तं साक्षात् दातास्मि नित्यं ऋतं वच्मि सत्यं वच्मि अवतु माम् अववक्तारम् अवसर्वतारम् अवधातारम् अवधातारम् अवाञ्छानमवशिष्यम् अवपश्यतात् अवपुरस्तात् अवतरातात् अवदक्षिणातात् अवचोद्गतात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वश्चिष्ठति सर्वं जगदिदं तैलयमेष्यति सर्वं जगदिदं तै प्रत्येति तं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितोऽसि नित्यं तं शक्तित्रयोदात्मकः तं योगिनो ध्यायन्ति नित्यं तं ब्रह्मत्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मवोद्भवस्वरं गणादिं पूर्वमश्चार्णवर्णाधिं तदनन्तरम् अनुस्वारः परतरम् अर्धेन्दुलसितं तारेणिक्यमेतदेव मनःस्वरूपं रकारः कोहुर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यमरूपं बिन्दुरुत्तररूपं नादसन्धानां संहितासन्धिः सैषा गणेशविद्या गणकर्षिः रुचिद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणीं रथं च वरदं हस्तैर्बिभ्राणामूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवजगत्कारणमच्युतम् आविर्भूतं च सृष्टोदौ प्रभृते